अपणितं किं ततस्तत इति? हंजे, किं मया मन्त्रितं? अर्जुके स्नेह पृच्छति न पुरो भागिता किं चिन्तयते? हंजे, त्वं तावत् किमिति तर्कयसि? अप्रयोजनतया गणिकाभावस्य अर्जुका कमपि कामयत् इति तर्कयामि। सुष्ठु त्वया कृतम्, अवञ्चिता ते दृष्टिः, ईदृश्वर्णैव। अनलङ्कृतामपि अर्जुकां मण्डितामिव पश्यामि। कामो हि भगवान् अनवगीत उत्सवः तरुणजनस्य। हताशे उत्कण्ठितव्ये कातिरतिः? अर्जुके इच्छामि प्रष्टुं बहुमानेव रमणीयः कश्चित् राजकुमारः। हंजे, रन्तुम् इच्छामि, न सेवितुम्। किन्नु खलु विद्याविशेष रमणीयः कश्चित् ब्राह्मणदारकः। अस्ति अति बहुमतो विश्वम्भः, पूजनीय खलु स जनः। किन्नु खलु वनिगदारकः कश्चित् आगन्तुकः। उन्मत्तिके आशाछेदम् उत्कण्ठमाना का सहते? किं न शक्यं श्रोतुं कोऽस्माकं मनोरथा उक्तः। हंजे, किं त्वं कामदेवानुयाने नागतासि? ननु आगता अस्मि। केनोदासीनं मन्त्रयसि? भणतु भणतु अर्जुका भणतु। हंजे, अस्ति सार्थवः पुत्रः आर्यचारु दत्तो नाम। येन शरणागता त्वं रक्षिता। स एव। हाधि दरिद्रः खलु सः? अतः खलु काम्यते, अतिदरिद्रपुरुष सत्ताङ्गणिका अवचनीया भवति। अर्जुका उद्धृतपुष्पं सहकारं मधुकरा उपासते। हंजे, एवम् उपासते, ते मधुकरा इति पृच्छन्ते। किं विभव मन्दतया वेशवास प्रसंग कातरो दुःखमिति नागच्छेत्? ननु अहं तं कामये। यदि एतावान् बहुमानः किं न विश्रियते? न खलु, न गच्छामि, किन्तु सहसा विस्तृतः प्रत्युपकार दुर्लभतया पुनर्मे दुर्लभो भवेदिति विलम्बे। किम् एतत् निमित्तं तत्रैव सः अलङ्कारः स्थापितः? ईदृशमेव। आर्ये शरणागतोऽस्मि। अलम् आर्यस्य सम्भ्रमेण। कः इदानीम् एषः? उन्मत्तिके, किं शरणागतः पृच्छते? अपि नाम साहसिको भवेत्? उन्मत्तिके, गुणवान् रक्षितव्यो भवति। पश्यतु आर्य, भीता अथवा प्रदर्शिता, आपन्ना अथवा सुलभचारित्र वञ्चना अपराधयितुं समर्था भवन्ति। भवतु भवतु, विश्वस्तो भवतु आर्य, गणिका खल्वहम्। अभिजनेन न शीलेन। हंजे, एवमेव। अर्जुका आर्य पृच्छति कुत आर्यस्य भयम् इति? आर्ये धनिकात्। यद्येवम् आसनं दीयताम् आर्यस्य। उपविशतु आर्यः। पूजा विशेषेण जानामि कार्यमिति। हंजे, एवमेव। अच्युका तथा आर्य राजमार्ग विश्वस्त संपातं कर्तुं इच्छति अर्जुका, कस्य किं कर्तव्यम्? सिढ़ोतु आर्य, पाटलिपुत्र मे जन्मभूमि प्रकृत्या वडिक अहम्, ततो भाविधे परिवृत्ततया दशया संवाहक वृत्तिम उपजीवामि। संवाहक आर्य सुकुमारा कला शिक्षिता आर्येण। कला इति शिक्षिता आजीविका इदानीं संवृत्ता। निर्वेद सूचकमिव वचनम् आर्यस्य, ततस्ततः? अर्जुके, सा इदानीम् अहम् आगन्तुकानां श्रुत्वा पुरुष विशेष कौतूहलेन आगतोऽस्मि इमाम् उज्जयिनीम्। ततस्ततः? ततः इह आगतमात्रे एव कश्चित् सार्थवाह पुत्रः समासादितः। कीदृशः? अर्जुके, तस्य कुलपुत्रस्य चातुर्भागमपि सुदीर्घेणापि ग्रीष्मदिवसेन वर्णितुं न शक्यं, किं बहुना दक्षिणतया परकीयम् इव आत्मनः शरीरं धारयति। हंजे, किं न खलु आर्य चारु दत्तस्य गुणानाम् अनुकरोति? ममापि कौतूहलम् अस्ति, को न खलु उज्जयिनीम् आत्मनो गुणैर्मण्डयति। ततस्ततः? ततः सा विभव मन्दतया स्वाधीन परिजनो विसर्जित कुटुम्ब भ्रमणश्चारित्र मात्रावशेषा सार्थवाहकुले प्रतिवसति, अहमपि तेन आर्येण अनुज्ञातः अन्यम् उपतिष्ठाम् इति। सम्प्रति जातनिर्वेदो दग्धशरीररक्षणार्थं द्युतोपजीवी संवृत्तः। ततस्ततः? ततो बहूनि दिनानि मया पराजितेन पुरुषेण कदाचित्, अहमपि दशसु सुवर्णेषु पराजितोऽस्मि।
किं स दरिद्रः? ततो द्वेषमार्गे यद्रच्छोपनतः समासाधितोऽस्मि तस् भयने प्रविष्टः एवम् आर्या जानातु। अहो अत्याहितम्, एवं खलु मन्ये वासपादप विनाशेन पक्षिण अहिण्णन्तीति। हला एहितं जनं विसर्जय। अज्जुके विसर्जिता सा जनं परितुष्टो गतश्चः। अनुगृहीतोऽस्मि। गच्छतु आर्यः, सुहृज्जन दर्शनेन प्रीतिं निर्वर्तयितुम्। अत्यैव वदासि निर्वेदे प्रव्रजेयम्। गच्छामि तावत् अहम्। गच्छतु आर्यः पुनः दर्शनाय। विचित्तिके विचित्तिके। हंजे किम् एतत्? विप्लब्धोऽस्मि। वातायन निष्क्रमित पूर्वकायया अवनमित पयोधर्या कर्णपुरस्य मम परियस्पन्दो अज्जुकया ये न दृष्टा। लघु जनस्य सुलभो विस्मयः, किं ते उत्सेकस्य कारणम्? श्रोतु अज्जुका, एषा उग्रवेगेन अवगहन् निवर्तितेन प्रस्तुत मदगन्धं राजमार्गं कुर्वता मङ्गलहस्तिना भद्रको पोत्केन अनेक पुरुष संकुलेषु राजमार्गेषु उत्तरीये पटविरागतया अधिक लक्षणीय कश्चित् प्रवर्जिता समासादिता। ततस्ततः? ततो मया हस्ती हस्त मर्द ताड्यमानो दंता अंतरा परिवर्तमान। हस्ती हस्त पतित चरणा हा हा विपाटितो हा हा दैति जनवादे संवृत्ते। ततः दत्ताकर प्रहरेण परिवर्तितम हस्तिनम कृत्वा मोचितम सह परिव्राट। प्रियं मे, ततस्ततः? ततः सर्वो जनभन्ति अहो चेटस्य कर्म इति नापुनः कश्चित् किमपि इच्छति दातु। ततः जुके केनापि कुलपुत्रेण उचितानि आभरण अस्थानि विलोक्य अंगुष्ठेन अन्यापि पुनर्लब्धं प्रेक्ष्य देवमुपलभ्य दीर्घं निःस्वस्य एतावन्मे विवैति कृत्वा परिजन हस्ते अयं प्रवारक प्रेषित। हंजे कोनु खलु आर्य चारुदत्तस्य गुणान् अनुकरोति? ममापि कौतूहलम् अस्ति, कोन खलु एषः? केनापि साधुना पुरुषेण भवितव्यम्। साधु पृच्छतां तावत्। हंजे एकपक्षपातिता सर्वगुणान् हन्ति। भद्र अस्य नाम त्वं जानासि? न खलु जानामि। अति लघु त्वया कृतम्। यदि एवम् इह त्वया क इति मन्त्रिता? अहम् एतावत् तु जानामि भद्रको अविस्मयति। एहि तं जनं पश्यामः। पश्यतु पश्यतु अजुका एतत् गच्छति। आसीत् अद्य वीणा मया संध्याकालः, इदानीं निद्रा बाधते। इयं हि निद्रा नयनावलम्बिनी ललाटदेशादुपसर्पतीव माम्। अदृश्यमाना चपला जरेव या मनुष्यवीर्यं परिभूय वर्धते। मैत्रेय सुप्रियताम्। आर्यमैत्रेया उत्तिष्ठा उत्तिष्ठा। भवती किमेतत्? इदं सुवर्णभाण्डं षष्ट्यां सप्तम्यां परिवर्तय। अष्टमी खलु अद्य? रे इदं तत् स्वकं वसन्तसेनाया स्वकं। आम् भणतु भणतु भर्तृदायका गृहाणयति। मैत्रेया गृहाणयतत्। वयस्य किं निमित्तम् अयम् अलङ्कारः अभ्यन्तरचतुश्शालं न प्रवेश्यते? मूर्ख, बाह्यजनधारितम् अलङ्कारं गृहजनो न द्रक्ष्यति। कागतिः आनय गृह्णामि चोरैर्गृह्यमाणम्। वयस्य किं निमित्तं प्रावारकः तस्मै गणिकापरिचारकाय दत्तः? सानुक्रोशतया। इहापि सानुक्रोशता। वयस्य मम एवं भवत्
हरितगर्धव भूम्याम एव प्रलुठा निद्रा मां बाधते तुष्णीं भव श्वेतां सुखप्रबोधाय भयं अहमपि सुखं शैष्ये। कृत्वा शरीर परिणाह सुख प्रवेशम शिक्षा बलेन च बलेन च कर्म मार्गम गच्छामि भूमि परिसर पलघृष्ट पार्श्वो निर्मुच्यमान इव जीर्ण तनुर्भुजंगः। ओहो वृक्षवाटिका पक्ष द्वारे संधिं कृत्वा प्रविष्टोऽस्मि यावत् चतुःशालम् उत्सर्पामि। कामं नीचैदं वदन्ति विबुधा सुप्तेषु यद् वर्तते विश्वस्तेषु हि वञ्चना परिभव शौर्यं न कार्कश्यता स्वाधीनावचनीयता पितु वरं बद्धो न सेवाञ्जलि मार्गश्चेष नरेन्द्र सौप्तिकवधे पूर्वं कृतो द्रोणिना यद्वा तद्वा भवतु किं वा न कारयति मन्मथ यावदारभे कर्म। देशः कोनु जलावशेक शिथिल छेदो न शब्दो भवेत् भित्तीनां कनु दर्शितांतर सुख संधि करालो भवेत् क्षारक्षीणतया चलिष्ट कृशं हर्म्यं क्व जीर्णं भवेत् कुत्र स्त्रीजन दर्शनं च न भवेत् स्वान्तश्च यत्नो भवेत्। यम वास्तु विभाग क्रिया ओम नमः खरपटाय ओम रात्रि गोचरेभ्यो देवेभ्यो नमः। अथ केनेदानि संधिच्छेदन मार्ग सूचितव्यः ननु दिवा ब्रह्मसूत्रं रात्रौ कर्मसूत्रं भविष्यति। संकेतैव साक्ष्य श्रमणिको निद्रां न लभे वामं मे अक्षि खलु स्पन्दते चोरः संधिं छिनत्तीव पश्यामि। यदि एतादृशी अवस्थार्थानां जात्या एव दरिद्रः भवामि। मूर्ख धित्वां दारिद्र्यम् अभिलषसि जगति दीप अप्सरामिता सज्जल का खलु अहम मार्जारः प्लवने वृकः अपसरणे श्येनो गृहालोचने निद्रासक्त मनुष्य वीर्यतुलने संसर्पणे पन्नगः मायावर्ण शरीर भेदकरणे वाग्देश भाषान्तरे दीपो रात्रिसु संकटेति मिरम वायुस्थले नौझरे। Thank you.
आगन्तुकत्वात् अविदिति समृद्धविस्तरः न च इदानीं कञ्चित् परिच्छदविशेषं पश्यामि किन्नु खलु दरिद्रे एव अयम् न किञ्चित् लभामि गच्छामि अहम् भाण्डं कथं स्वर्णभाण्डमित्यहं किं वा दृष्ट्वा अभिभाषते अहोस्ति सत्त्वं लाघवात् स्वप्नायति वा पश्यामस्तावत् अविहा निर्वापितः दीपः को वयस्य मुषितोऽस्मि भृत्योत्पथ प्रभृत्तैव वणिगनिद्रां न लभे मम ब्रह्मत्वेन सापितोऽसि यदि न गृह्णासि गृहाण स्वर्णभाण्डकम् न गृह्णामि गृह्णामि यावत् गृह्णातु इति अहं भृत्योत्पथ प्रभृत् भाण्डकैव सुखं शैष्ये सुखं स्वपिः महाब्राह्मण सुखं स्वपिः विश्वासात् ब्राह्मणेन मया दातव्यम् अहं भारितं मया भिक्तु खलु दारिद्र्यम् अनिर्वेदं च यौवनं यत् इदमं दारुणं कर्म निन्दामि च करोमि च दातव्यं भविष्यति
दास्यामि। हा देख खलितालिपत्रमेतत्। स इदानीं परिचयो मां विडम्बयति। किम् इदानीं करिष्यामि? भवतु दृष्टं मम जातिकुलात् लब्धा शतसहस्रमूल्यमुक्तावली। रामपि आर्यपुत्र शौटीरतया प्रतीक्षति। भवतु एवं तावत् करिष्यामि। अस्य उत्पादितस्य अंधकारस्य अपराधस्य कृते भवन्तं शीर्षेण प्रसादयामि। प्रतीच्छतु भवानत्र। किमिदानीं मां बाधते? मन्ये भवानस्तावत् अविश्वासी शीलज्ञो मम नित्यशः। किं पुनः सकलाजीवी वञ्चनापण्डितो जनः? मन्ये मया मन्दभाग्येन कुम्भीलस्य हस्ते दत्तम्। हाधिक् रदनिके आर्य मैत्रेय शब्दापय। आर्य मैत्रेय भर्तृगारिका तो हम शब्दापयति। भवति किं मां शब्दापयति? आर्य मैत्रेय इमं प्रतिग्रहं प्रतिग्रहाण। अवस्था विरुद्धा खलु अयं प्रदानविभवः, कुतः एतस्य आगमः? ननु षष्ठी उपवसामि, सर्वसार विभवेन ब्राह्मणेन स्वस्ति वाचयितव्यम् इति एष अस्य आगमः। अष्टमी खलु अद्य? प्रमादात् अतिक्रमः कृतः, अद्य पूजा निवर्त्यते। अननुरूपतया प्रदानस्य आक्रोशैव प्रतिभाति। भवति रदनिके इदानीं किं करिष्यामि? किन्नु खलु तस्मै जनाय दातव्यं भविष्यति इति एतत् निमित्तं भर्तृदारकः संतप्यते। भर्तृदारिक तव हस्ते दत्त्वा आर्यपुत्रम् अनिनं करिष्यामि इति एव करोति, तद् गृहाणेतत्। उदकसम्भवतया मुक्तावल्या तव च उपचारदुर्लभतया गृहाणेतत्। सर्वं तावत् तिष्ठतु, रोदतीव भवत्याः दृष्टिः। देवकुलधूमेन रोदिता। तत्र भवता चारुदत्तेन शापितासि यदि अलीकं भणसि। अधिक एषा वाचा अश्रुभिः दुःखं रक्षित्वा सूचयित्वा च गता। भोः इदं किमेतत्? सदृशकुलदारसङ्ग्रहस्य फलम्। किं ब्रह्मणि माम् अनुकम्पते? एवमिव धिक् आत्मानम्, अद्य हतोऽस्मि। मयि द्रव्यक्षयक्षीणे स्त्रीद्रव्येणानुकम्पितः, अर्थतः पुरुषो नारी, या नारी सार्थतः पुमान्। तत्र भवति हृदयेन याचति, अहं त्वां शीर्षेण याचे। प्रयच्छतु अत्र भवान्। वयस्य इमां मुक्तावलीं गृहीत्वा वसन्तसेनाया सकाशं गच्छ। अहो अल्पमूल्यस्य सुवर्णभाण्डकस्य कृते शतसहस्रमूल्या मुक्तावली निर्यातयितव्या। वयस्य मम एवं यं समालक्ष्य विश्वासं न्यासोऽस्मासु कृतस्तया तस्यैतन्महतो मूल्यं प्रत्ययस्य प्रदीयता। गच्छ मैत्रेय, गच्छ। Thank you.
भर्तृधारिका ईदृशैव हञ्जे त्वं तावत् दक्षो वेशवासजन इति जनवादं पूरयन्ते लीकं भणसि किमितत् वेशवासजनः सर्वो दक्षिणो भवति इति अतिसदृश इति मम हृदयम् अभिरमते परमार्थतः एव प्रशस्यते ननु कामदेवः हञ्जे सखी जनेन अभस्नीयत्वम् आत्मनः परिहरामि एतत् युज्यते सखी जन सपत्निको गणिका जनो नाम सुखम अज्जुकाया हंजे स्वागतम ते अज्जुके अम्बा ज्ञापयति इदं द्वारं प्रविष्टं पोष्करं उपावर्तितं प्रमाणं तत् त्वरमाणमण्डना गृहीतव गुण्ठन आगच्छतु इति इह अलङ्कारम् अलङ्करोतु अज्जुका किम् आरेचारु दत्तमण्डयिष्यति नहि येन अलङ्कार प्रेषित स राज्याल संस्थानक अबेहि अविनीते प्रसीदतु प्रसीदतु अज्जुका सन्देशं खलु मन्त्रे उत्तिष्ठ उत्तिष्ठ कुसन्देशम् अस्तुयामि न त्वां किमहम् अम्बां भणामि भणम्बां यदा आर्य चारुदत्त अभिसारयितव्यः तदा एव मण्डयामि इति तथा दृष्ट्या कर्मान्ते प्रभातम् यावदिदानीं वसन्तसेनायाः परिचायिकायाः मदनिकायाः निष्क्रयार्थं मया कृतम् इयं वसन्तसेनायाः गृहं यावत् प्रविशामि यावत् शब्दापयामि मदनिके मदनिके सज्जलकस्य एव स्वरः व्यापित अर्जुका तद् उपसर्पिष्यामि यमस्मि इतः तावत् किं त्वं शङ्कितवर्ण इव न खलु किञ्चित् कथयितु कामः हञ्जे इदं चित्रफलकं शयनीय स्थापय कुत्र गता हताशा अथवा अदूर्गतया भवितव्यम् अमो इयं सा अति स्निग्धया केनापि मनुष्येण सह पिबन्ती सह मन्त्रे माणा तिष्ठति तर्कयामि एषः कोऽपि क्रयेण मां याचते श्रूयतां रहस्यम् अयुक्तं पर रहस्यं श्रोतुम् अहं गमिष्यामि अपि वसन्तसेना अहम् अधिकृते तस्यां कथायां भवतु श्रोष्यामि तावद् भविष्यति किं दास्यति त्वां निष्क्रयेण स एव एषः भवतु श्रोष्यामि सज्जलक मम प्रदानं प्रथममेव अज्जुकया उक्तम् तेन हि इमम् अस्यै प्रयच्छ पश्यामि तावत् गृह्यताम् दृष्टपूर्वीवयमलङ्कारः मदीय इव अयम् अलङ्कारः भण भण कोऽस्य आगमः त्वत्स्नेहात् साहसं कृतम् साहसिकः आह अज्जुकायाः खलु अस्य आकृतिः कर्मदारुणतया उद्वेजनीया संवृत्ता हार्दिक मम कृते उभयं संशयितं संप्रीतं तव शरीरं चारित्रं च उन्मत्तिके साहसे खलु श्रीः वसति अपण्डितः खलु असि को हि नाम जीविते शरीरं विक्रेषयति अथ कस्य गेहे इयं विश्वास वञ्चना कृता यथा प्रभाते मया श्रुतं श्रेष्ठचत्वरे प्रतिवसति सार्थवाह पुत्रः चारुदत्तो नाम सत्यं भण सार्थवाह कुले साहसं कुर्वता त्वया कश्चित् कुलपुत्रः शस्त्रेण अस्ति परीक्षतो व्यापादितो वा सुष्ठु मयापि प्रष्टव्यम् एतया पृष्टम् मदनिके एतावत् किं न पर्याप्तं द्वितीयम् अपि अकार्यं करिष्यामि न खलु तत्र शस्त्रेण कश्चित् परीक्षतो व्यापादितो वा सज्जलक सत्यं सत्यं साधु सज्जलक प्रियं मे किं किं प्रियमिति यः ईदृशं मदनिके मित्रं च मां व्यपदिशसि अपरं च यासि सज्जलक शृणु अज्जुकायायम् अलङ्कारः एवमेव एवं सन्तप्यते तर्कयामि एतेन अकार्यं कृतं मदनिके एवं गते किं कर्तव्यं तत्रैव निर्यातय न हि मण्डयिष्यति अज्जुका अत इदानीं सः अमर्षाद् मां चोर इति रक्षपुरुषैः ग्रहयिष्यति चेत् तत्र किं करिष्यामि मा विभिः कुलपुत्रः खलु स गुणानां परितुष्यति साधु भद्रे अवक्तव्या असि अलङ्कृता एवेतेन वचनेन सर्वथा न सक्षामि गन्तुं शक्नोमि अयम् अन्य उपायः कोऽन्य उपायः
ननु तव रूपज्ञ अज्जुका अपि सात्वः पुत्रश्च न खलु तेन हि इमं तावत् अलंकारं तस्य सात्वः पुत्रस्य वचनात् अज्जुकाय निर्यातय एवं च कृते त्वं रक्षितः स आर्य च अनिर्विन्नो भविष्यति अहं च पीडिता न भविष्यामि अथवा अज्जुकां च पुनः वञ्चयित्वा पुनरेव दासभावो भवेत् मदनिके प्रीतोऽस्मि भवतु अभ्यन्तरं प्रविश्य उपविशामि सज्जलक आगच्छ कामदेव कुले मां प्रतिपालय अहम् अवसरं ज्ञात्वा अज्जुकाय निवेदयामि बाढम् सुखम् अज्जुकाय एषः सात्वाह पुत्रस्य सकाशात् कश्चित् ब्राह्मण आगतो अज्जुकां द्रष्टुं गच्छ शीघ्रं प्रवेश एनम् एतु आर्य अहो घड़िका वाटस्य सस्त्रीकता नाना पट्टण समागतैः आगमिकैः पुस्तकानि वाच्यन्ते वीणाः वाद्यन्ते चाहार प्रकाराः योजयन्ते सुवर्णलङ्काराः आदरेण अलङ्कारान् योजयन्ते शाजुका उपसर्पतु आर्य स्वस्ति भवत्ये स्वागतम् आर्यस्य हञ्जी आसनम् आर्यस्य पादोदकं च सर्वम् आनयतु भोजनं भर्जयित्वा उपविशतु आर्य प्रतीक्षतु आसनं भवति अहं किञ्चित् भणितुम् आगतः अवहिता अस्मि कियन्मात्रं खलु तस्य अलङ्कारस्य मूल्यप्रमाणं किन्निमित्तं खलु आर्यः पृच्छति शृणोतु भवती तत्र भवतः चारुदत्तस्य गुणायण प्रत्यायन प्रभृतिनिमित्तं तस्य अलङ्कारस्य त्वया तस्मिन् निक्षिप्तः सा तेन द्यूते हारितः द्यूते युज्यते ततस्ततः ततः तस्य अलङ्कारस्य मूल्यभूताम् इमां मुक्तावलिं प्रतीक्षतु भवती धिक्करु गणिकाभावं लुब्धेति मां तुलयति यदि न प्रतीक्षामि स एव दोषो भविष्यति इदं गृह्णातु भवति आनयतु आर्यः गृह्णातु कः अपि उपचारः न एतया भणितः एवं भवतु भवति अज्जुके सार्थवः पुत्रस्य सकाशात् कश्चित् मनुष्य आगत इच्छति द्रष्टुम् अज्जुकां किं दृष्टपूर्वो न दर्शनो वा न हि तदीयमेव प्रतिभाति गच्छ प्रवेश एनं तथा अहो रमणीयता अद्य दिवसस्य कष्टा खलु आत्मशङ्का नाम स्वैः दोषैः भवति शङ्कितो मनुष्यः एषा अर्जुका उपसर्पतु आर्य सुखं भवत्यै स्वागतम् आर्यस्य हञ्जी आसनं दीयताम् आर्यस्य भवतु भवतु गृहीतम् आसनं त्वरितरम् अनुष्ठेयं किञ्चित् कार्यम् अस्ति एवं भणतु आर्यः आर्य चारुदत्तेन अस्मि प्रेषितः यस्तावद् अलङ्कार मम हस्ते निक्षिप्तः स तु असम्भोगमलिनतया गृहस्य असान्निध्यात कौटुम्बिकानां दुरारक्ष तद् गृह्यतामिति इमं तस्मै आर्य चारुदत्ताय एव ददातु आर्यः भवति न खलु अहं तत्र गच्छामि अहं जानामि तस्य देहे साहसं कृत्वा आनीयतो अयम् अलङ्कारः कथं विदितोऽस्मि अनया चतुरिके अज्जुके किम् एतत् मा खल्वेवं मन्त्रयित्वा आर्य असि इदानीं संवृत्ता गृह्णातु आर्यः
No, no, no.